जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। दाने धातुः धातोः स्वरः कः? उदात्तः इति मन्ये। अनुदात्तेत् दद इति भवेत्। अयं धातुः अन्यः डुदान्यदाने इति धातुः अन्यः ददाति इति तस्य रूपं भवति। अयं तु आत्मनेपदी डुदान्य दाने इति अन्यः धातुर्वर्तते। दाणदाने इत्यपि अन्यः धातुर्वर्तते। दाण इति यच्छति इति भवेत् तस्य रूपं। तस्मात् एतयोर्विषये एतेषां विषये भ्रान्तिः परिहार्या वर्तते। अस्य उदात्तत्वात् सेट्त्वं भवेत्। अनुदात्तमित आत्मनेपदम् इति एतस्माद् धातोः आत्मनेपदं भवेत्। लटि रूपाणि दद लट् शप् त इत आत्मनेपदानां टेरे ददते इति भवेत्। ददते ददेते ददन्ते ददेथे ददध्वे ददे ददावहे ददामहे। लिटि कश्चन विशेषः वर्तते। तत्र दद लिट् दद लिटः स्थाने किं कः आदेशो भवेत्? लिटः स्थाने त, तस्य स्थाने लिटस्तझयोरेशिरेच् इति एष् आदेशः दद ए इति भवेत्। अधुना अभ्यासः द्वित्वम् अभ्यासः इति न द्वित्वं दद दद ए अभ्यासकार्याणि हलादिशेषः इति द दद ए द दद ए अधुना किं भवेत्? पूर्वम् अस्माभिः किञ्चित् सूत्रं दृष्टम्। अत एकहल् मध्येनादेशादेर्लिटि इति। अत एकहल् मध्येनादेशादेर्लिटि ततः परं थलि च सेटि इति द्वे सूत्रे अस्माभिः पूर्वं विचारिते वर्तेते। तस्य लघुकौमुद्यां कः अर्थः वर्तते? कौमुदीकारः किं वदति? अत एकहल् मध्ये नादेशादेः लिटि लिट् अनमित्तात् आदेशः अनमित्त इति न लिन्निमित्तादेशादिकं न भवति यदङ्गम्। लिन्निमित्तादेशादिकं न भवति यदङ्गम् तदवयवस्य
असंयुक्त हल मध्यस्थ्य असंयुक्त हल मध्यस्थस्य अतः एत्वम् एकारादेशः अभ्यासलोपश्च कदा लिटि परे किति लिटि परे किति लिटि परे अयं लिट् कित् अस्य कित्वं कथं भवेत् असंयोगा लिट् कित् असंयोगा लिट् कित् इति अस्य कित्वं भवेत् तस्य अंगं किम् इदं तस्य अंगं दद् इति तस्य अंगं तत्र अंगस्य आदौ आदेशः नास्ति लिन्निमित्तादेशः नास्ति तस्मात् इदम् अंगं लिन्निमित्तादेशादिकं न भवति तस्मात् अनादेशादेः इति सूत्रस्य अंशः अत्र वर्तते तस्मात् अत्र अकारः असंयुक्त हलोर् मध्ये अकारः वर्तते एकहल् मध्ये इति सूत्रे वर्तते असंयुक्त हलोर् मध्ये असंयुक्तयोः द्वयोः हलोर् मध्ये अकारः वर्तते तस्य अकारस्य स्थाने एकारः आदेशो भवेत् अभ्यासस्य लोपश्च भवेत् तस्मात् किं भवेत् अस्य दकारस्य अकारस्य च लोपो भवेत् दकारस्य दकारादुपरि वर्तमानस्य अकारस्य एत्वं भवेत् देद देद् ए देदे इति देदे इति यत् हिंदी भाषया कथ्यते देदे तथा भवेत् किन्तु तथा न भवेत् अत्र न अन्यत् सूत्रं वर्तते तस्य यद्यपि एत्वम् अभ्यासलोपश्च प्राप्तौ तथापि तयोर्निषेधार्थम् अन्यत् सूत्रं वर्तते न शसददवादिगुणानाम् इति न शसददवादिगुणानाम् इति द्विपदं सूत्रं द्वौ पदौ न इति अव्ययं षष्ठी बहुवचनान्तम् अनुवृत्तिः नीति वा किङ् इति किति इति पर्याप्तं तत्र लिडेव भवेत् अग्रे किति लिटि थलि च सेटि सेटि अतः अभ्यासलोपः अंगस्य एत् एत् एतावदिति मन्ये दद वादि गुणानाम् अंगानाम् अतः एत् अभ्यासलोपः च न
किति लिटि सेटि थलि च। शसददवादिगुणानाम् अंगानाम् एतेषाम् अंगानाम् शस इति शस हिंसायाम् इति धातुर्वर्तते। शसु हिंसायाम् इति भ्वादिगणे कश्चन धातुर्वर्तते शसु हिंसायाम् इति। दद इति दद धातुः दाने वादि वकारादयः धातवः। वादि नाम वकारादिः इत्यर्थः। वकारादयः ये केचन धातवः वर्तन्ते ते सर्वेपि गृह्यन्ते। गुणानां नाम गुणशब्देन विहितः यः वर्तते तस्य अकारः। कस्मिंश्चित् धातौ पूर्वं किञ्चित् अन्यत् स्यात्, ऋकारः वा ऋवर्णः वा उवर्णः वा किञ्चित् अन्यत् स्यात्, परं गुणशब्देन यदि अकारः श्रूयते तर्हि तादृशस्य गुणस्य अवयवभूतः अकारः अत्र गृहीतो वर्तते। अत्र गुणानाम् इति अस्य विशेषणत्वं न स्यात्। वादीनाम् अंगानां गुणस्य च, वादीनाम् अंगानां गुणस्य च गुणः इति अंगस्य संज्ञा न स्यात्, अंगस्य अवयवः एव गुणः स्यात्। तस्मात् गुणशब्दः पृथक् करणीयो वर्तते। न शसददवादिगुणानां शसेः ददेः वकारादीनां गुणशब्देन विहितः यः अत्र गुणशब्देन विहितस्य इति शब्देन विहितस्य, गुणशब्देन विहितः इति वर्तते, विहितस्य इति साधीयान् पाठः। कश्चन अन्यः पाठः तथा वर्तते, अस्मिन् संस्करणे गुणशब्देन विहितः इति वर्तते, विहितस्य इति साधीयान्। गुणशब्देन विहितस्य च, तत्र च इति अपेक्षितो वर्तते। गुणशब्देन विहितस्य च यः अकारः इति। गुणशब्देन विहितस्य च योकारः। गुणशब्देन विहितस्य च योकारः च यः अकारः तस्य एत्वाभ्यासलोपौ न शसेः शसुहिंसायां धातोः वकारादीनां धातूनां यः अकारः वर्तते। अकारः इत्यस्य अनेन अन्वयः। गुणशब्देन विहितस्य च यः अकारः इति अनेनापि अकारः इत्यस्य अन्वयः।
शसेः ददेः वकारादीनां यः अकारः अवयवभूतः यः अकारः अपि च गुणशब्देन विहितः यः वर्तते तस्य यः अकारः तत्र गुणशब्दः एव अकारः गुणशब्देन विहितः एव अकारः न स्यात् कदाचित् अकारः एव गुणशब्देन विहितः स्यात् कदाचित् अकारः एव गुणशब्देन विहितः न स्यात् तस्मात् गुणशब्देन विहितस्य यः अकारः इत्यपेक्षितम् तत् कथमिति चेत् कदाचित् ओकारः स्यात् कदाचित् गुणशब्द गुणवर्णाः के गुणसंज्ञकाः वर्णाः अ ए ओ कदाचित् ए वा ओ वा विहितः स्यात् गुणशब्देन यथा ए भवेत् तदा एचो यवायावः इति अय् स्यात् तत्रापि कदाचित् अकारो भवेत् अयमप्यकारः गुणशब्देन विहितस्य एकारस्य अवयवः अपि च ऋवर्णस्य स्थाने अर् अयमप्यकारः स्यात् तस्मादेव गुणशब्देन विहितस्य यः अकारः इत्यपेक्षितः तत्र अवयवषष्ठ्यन्तम् अपेक्षितम् तस्य अकारस्य एत्व अभ्यासलोपो न अत एकहल् मध्ये नादेशादेर्लिटि थलि च सेटि इति प्राप्तयोः एत्वाभ्यासलोपौ इति प्राप्तौ एत्वाभ्यासलोपौ अत्र न भवेताम् दददे इति भवेत् दददे दददाते दददिरे दददिशे दददाथे दददिध्वे दददे दददिवहे दददिमहे दददे दददाते दददिरे दददिशे दददाथे दददिध्वे दददे दददिवहे दददिमहे अन्यानि रूपाणि सरलानि वर्तन्ते लुट् लकारे किं भवेत् ददिता इति भवेत् सरलं ददिता ददितारौ ददितारः इत्यादीनि रूपाणि भवेयुः ददिता ददितारौ ददितारः ददितासे ददितासाथे ददिताध्वे ददिताहे ददितास्वहे ददितास्महे इति लृट् ददिश्यते ददिश्येते ददिश्यन्ते ददिश्यसे ददिश्येथे ददिश्यध्वे ददिश्ये ददिश्यावहे ददिश्यामहे इति लोट् लकारे ददतां ददेतां ददन्ताम् इति लङ् लकारे अददत अददेताम् अददन्त इति विधिलिङ् लकारे ददेत ददेयातां ददेरन् इति आशीर्लिङि ददिशीष्ट ददिशीयास्तां ददिशीरन् अददिष्ट लुङि लुङि अददिष्ट अददिशाताम् अददिशत अददिष्ट अददिशाताम् अददिशत लृङि अददिश्यत अददिश्येताम् अददिश्यन्त इति अन्यानि रूपाणि स्वयमेव कर्तुं शक्यन्ते
त्रपूषलज्जायां अत्रापि लिटि एव विशेषो वर्तते। लिटि एव विशेषो वर्तते। त्रप लट त्रप शप त त्रप टित आत्मनेपदानां टेरे त्रपते त्रपते लज्जां करोति इत्यर्थः। लज्जते इति। त्रपन्ते त्रपसे त्रपेथे त्रपध्वे त्रपे त्रपावहे त्रपामहे। अत्र लिटि लिटि किं भवेदिति विचार्यं। त्रप अभ्यासकार्याणि हलादिशेषः इति तकारः अकारः तत्रप ए इति भवेत्। अधुना किं प्राप्तम्? अत एकहल् मध्ये नादेशादेर्लिटि इति एत्वम् अभ्यासलोपश्च भवेतां वा न वा? अत्र यः अकारः वर्तते सः अकारः असंयुक्तहलोर्मध्ये नास्ति। अत्र तकारः रेफः अकारः इति संयुक्तहल् वर्तते। तस्मात् एकहल् मध्ये नास्ति। अकारः एकहलोर्मध्ये नाम असंयुक्तयोः हलोर्मध्ये नास्ति। तस्मात् एत्वाभ्यासलोपौ अत्र न प्राप्तौ। किन्तु अत्र एत्वाभ्यासलोपयोः प्राप्तिरिष्टा वर्तते। यद्यपि तेन सूत्रेण न प्राप्तौ तथापि अस्माभिः एत्वाभ्यासलोपयोः प्राप्तिः इष्यते। किमर्थम् इष्यते? लोके तथा प्रयोगो वर्तते। लोके तथा प्रयोगो वर्तते। यदा लोके तथा प्रयोगः वर्तते तर्हि पाणिनिनापि एत्वाभ्यासलोपार्थं एत्वम् अभ्यासलोपश्च विधातव्ये वर्तेते। तस्मात् अन्यत् सूत्रं भवति तृ फल भज त्रपः च इति। तृ फल भज त्रपश्च इति सूत्रम्। किमिति इत्यत्र किति इत्येव अंशः पर्याप्तः। किति इत्येव अंशः पर्याप्तः। तत्र किति लिटि सेटि थलि च अतः एत् अभ्यासलोपः अंगस्य।
तृफलभजत्रपः अङ्गस्य तृफलभजत्रपः इति समाहारद्वन्द्वः तस्मादेकवचनम्। तृफलभजत्रपः अङ्गस्य अतः एत् अभ्यासलोपः च इत्यस्ति। कितिलिटि सेटि थलि च परे तृफलभजत्रपः अङ्गस्य। तृ इति धातुविशेषः, तृधातुः, फल इति धातुः। तत्र तृप्लवनसन्तरणयोः इति धातुः, तृप्लवनसन्तरणयोः भ्वादिः तरति तृधातु। फलधातुः फलनिष्पत्तौ इति फलति इति। भजधातुः भजसेवायाम् इति धातुर्वर्तते। त्रपधातुः अधुना विचार्यते, त्रपोषलज्जायां धातुः। एतेषां धातूनाम् अकारस्य एकारादेशः अभ्यासलोपश्च कितिलिटि सेटि थलि च परे। तृफलभजत्रपश्च येषाम् अत एत्वम् अभ्यासलोपश्च स्यात् कितिलिटि सेटि थलि च येषाम् तृफलभजत्रपाम् अतः एत्वम् अकारस्य एकारादेशः अभ्यासलोपश्च स्यात् कितिलिटि, कितिलिटि परे सेटि थलि च परे। तत्र तृ इत्यत्र असंयुक्त हल् न स्यात्, तत्र संयुक्त हल् भवेत्, तस्मात् पृथवति। असंयुक्त हल् वर्तते, किन्तु तत्र यद्यपि अकारः वर्तते, सः अकारः गुणशब्देन विहितस्य अवयवभूतो वर्तते तृ इत्यत्र। अस्तु, तदधुना न विचारणीयम् अस्माभिः। त्रपधातुः विचार्यते चेत् पर्याप्तमिति मन्ये। अन्येषां धातूनाम् अपि कथम् एत्वं न प्राप्तम् इति विचारणीयं वर्तते, किन्तु अधुना तथा न विचार्यते चेत् वरमिति मन्ये। येषाम् अत्र त्रपधातुः ए इति वर्तते, त त्रप ए इति वर्तते। यद्यपि अत एकहल् मध्येनादेशादेर्लिटि
इत्यनेन सूत्रेण एत्वाभ्यासलोपौ न प्राप्तौ तथापि पृथग्विधानं वर्तते। एत्वाभ्यासलोपयोः पृथग्विधानं वर्तते। त्रिफलभजत्रपश्च। त्रपधातुः अभ्यासलोपः अस्य अकारस्य एत्वं त्रेप ए त्रेपे इति भवेत्। त्रेपे त्रेपाते त्रेपिरे। अत्र सर्वत्रापि कित्वं वर्तते लिटः। परस्मैपदेषु सर्वत्र कित्वं न स्यात्। अत्र तु सर्वत्र कित्वं भवति आत्मनेपदेषु। त्रेपे त्रेपाते त्रेपिरे मध्यमपुरुषे किं भवेत्? तत्र इड्विकल्पः वर्तते। थलि परे इड्वि थल् न तत्र किं तत्र वलादिः आर्धधातुकं वर्तते। तस्मात् इट् प्राप्तः किन्तु ऊदित्वात् इड्विकल्पः। त्रेपिषे इति भवेत्। इट्पक्षे त्रेपिषे इति भवेत्। इडभावपक्षे त्रेप्से इति भवेत्। त्रेपिषे त्रेप्से इति मध्यमपुरुष एकवचने रूपद्वयं स्यात्। त्रेपिषे त्रेप्से इति। झषि इति भवेत्। झलां झष् झषि इति सूत्रं वर्तते। झलां झष् झषि झलां झष् झषि इति सूत्रं वर्तते। तस्मात् पकारस्य स्थाने झष् आदेशो जबगडदस् झष् आदेशो भवेत्। पकारस्य आदेशो भवेत्। त्रेब्ध्वे इति भवेत्। त्रेब्ध्वे इति बकारादेशः। त्रेब्ध्वे त्रेपिध्वे त्रेब्ध्वे। उत्तमपुरुषे त्रेपे त्रेपे इति भवेत् एकवचने। त्रेपिवहे त्रेप्वहे त्रेपिवहे त्रेप्वहे इति द्वे रूपे। त्रेप्महे त्रेपिमहे इति। तत्र झषः अभावात् झष् आदेशो न भवेत्। झल् एव तिष्ठेत्। पकारः एव तिष्ठेत्। त्रेपे त्रेपाते त्रेपिरे त्रेपिषे त्रेप्से त्रेपाथे त्रेपिध्वे त्रेब्ध्वे त्रेपे त्रेपिवहे त्रेप्वहे त्रेपिमहे त्रेप्महे। लुटि किं भवेत्? तत्रापि इड्विकल्पः। त्रेपिता त्रेप्ता त्रेप्तारौ त्रेप्ता त्रेप्तारौ त्रेप्तारः इति इडभावे रूपाणि। इट् पक्षे त्रेपिता त्रेपितारौ त्रेपितारः इति इडभावः इति पक्षद्वयं वर्तते। तत्र त्रेपिता इति न मया किमुक्तं? त्रपिता
त्रपिता त्रप्ता इति भवेत्, त्रेपिता इति न। त्रपिता त्रपितारौ त्रपितारः इति इट् पक्षे रूपाणि, इडभावपक्षे त्रप्ता त्रप्तारौ त्रप्तारः इति। लृङ् लृट् लृट् इट् पक्षे त्रपिष्यते त्रपिष्येते त्रपिष्यन्ते, इडभावपक्षे त्रप्स्यते त्रप्स्येते त्रप्स्यन्ते इति। लोट् लोट् लकारे त्रपतां त्रपेतां त्रपन्ताम् इति एकमेव, तत्र विकल्पः नास्ति। विधिलिङ् लङ् अत्रपत अत्रपेताम् अत्रपन्त इति। विधिलिङ् त्रपेत त्रपेयातां त्रपेरन् इति। आशीर्लिङ् त्रपिशीष्ट इति भवेत्, इट् पक्षे त्रपिशीष्ट, इडभावपक्षे त्रप्सीष्ट इति भवेत्। त्रप्सीष्ट त्रप्सीयातां त्रप्सीयास्तां त्रप्सीरन् इति भवेत्। त्रप्सीष्ट त्रप्सीयास्तां त्रप्सीरन्। लुङ् इट् पक्षे अत्रपिष्ट अत्रपिशाताम् अत्रपिशत इति भवेत्। इडभावपक्षे अत्रप्त इति भवेत्। अत्रप्त, तत्र झलो झलि इति सकारस्य सिचः सकारस्य लोपो भवेत्। सिच् तो अडागमः एवं स्यात्। झल् झलः झलि परे, झलः परस्य सकारस्य लोपः झलि परे इति झलो झलीति सूत्रं वर्तते। तस्मात् अत्रप्त अत्रप्त अत्रप्साताम् अत्रप्सत, अत्रप्ताः तत्रापि झलो झलि, अत्रप्ताः अत्रप्साथाम् अत्रब्ध्वम् तत्रापि लोपो भवेत्, अत्रब्ध्वम् इति। ऊर्ध्वं झलो झलि सकारस्य लोपः, लोपात् परं तत्र झलां झष् झषि इति भवेत्, पकारस्य बकारादेशः, अत्रब्ध्वम् इति भवेत्। अत्रप्सि अत्रप्स्वहि अत्रप्स्महि इति उत्तमपुरुषे रूपाणि। इट् पक्षे अत्रपिष्ट अत्रपिशाताम् अत्रपिशत, अत्रपिष्ठाः अत्रपिशाथाम् अत्रपिड्ध्वम्, तत्र मूर्धन्यादेशो भवेत्, अत्रपिड्ध्वम् इति। अत्रपिषि अत्रपिष्वहि अत्रपिष्महि इति इट् पक्षे। इडभावपक्षे अत्रप्त अत्रप्साताम् अत्रप्सत, अत्रप्ताः अत्रप्साथाम् अत्रब्ध्वम् अत्रप्सि अत्रप्स्वहि अत्रप्स्महि इति। लृङि अपि इट् पक्षे अत्रपिष्यत अत्रपिष्येताम् अत्रपिष्यन्त इति। इडभावपक्षे अत्रप्स्यत अत्रप्स्येताम् अत्रप्स्यन्त इति। एवं त्रपूष्य लज्जायां धातोः रूपाणि। इतः परम् एवं आत्मनेपदिनः अत्र भ्वादिगणे केचन आत्मनेपदिनः एवं विचारिताः। भ्वादिगणे उभयपदिनः वर्तन्ते।
भ्वादिगणे केचन उभयपदिनः धातवः वर्तन्ते। ते अधुना विचार्यन्ते। शिन्यसेवायां धातुः, धातोः स्वरः उदात्तः इति मन्ये। अस्य ञकारः इत्, हलन्त्यम् इति ञकारः इत्। तस्मात् अयं धातुः ञित्, ञित् धातुः। धातोः ञित्वात् स्वरितञितः कर्तृभिप्राये क्रियाफले इति सूत्रं वर्तते। स्वरितञितः कर्तृभिप्राये क्रियाफले, तस्य कोऽर्थः? स्वरितञितः कर्तृभिप्राये क्रियाफले। ये स्वरितेतः धातवः ञितश्च धातवः, यदि धातोः इत् स्वरितं वा ञित् वा भवेत् तदा तत्र आत्मनेपदं, ततः धातोः आत्मनेपदं भवति। धातोः आत्मनेपदं भवति कदा? कर्तृगामिनि क्रियाफले। यदा क्रियायाः फलं कर्तारम् अभिप्रैति, कर्तारं गच्छति, तदा अस्य अस्माद् धातोः आत्मनेपदं स्यात्। अन्यथा अस्माद् धातोः परस्मैपदं स्यात्। तस्मात् कदाचित् अस्माद् आत्मनेपदं भवेत्, कदाचित् परस्मैपदं भवेत्। तस्मादयं धातुः उभयपदी इति कथ्यते। उभयपदी इति पाणिनिना न निर्दिष्टम्, अस्माभिः तथा अवगम्यते। यतः एतस्माद् धातोः कदाचित् आत्मनेपदं भवेत्, कदाचित् परस्मैपदं भवेत्, तस्मात् धातुः उभयपदी इति कथ्यते। तस्माद् यदा धातोः फलं कर्तारं गच्छति तदा आत्मनेपदं भवेत्। धातोः आत्मनेपदं भवेत्। आत्मनेपदं प्रत्ययः आत्मनेपदं भवेत्। श्री लट् आदौ परस्मैपदपक्षः परम् आत्मनेपदपक्षः इति उभयथापि उभावपि पक्षौ विचार्यौ वर्तेते। ति शप् शप् अत्र किं भवेत्? सार्वधातुकगुणः श्रे अति एचोयवायावः श्रय अति श्रयति इति भवेत्। श्रयति। शयति हरिम् इति श्रीः इति श्रीः इति शब्दस्य व्युत्पत्तिः। शयति हरिम् इति श्रीः। शयति शयतः शयन्ति। शयसि शयथः शयथ
शयामि शयावः शयामः। इतः परम् आत्मनेपदे आत्मनेपदपक्षः शयते इति भवेत्। सरलं शयते शयेते शयन्ते शयसे शयेथे शयध्वे शये शयावहे शयामहे इति। लिट् श्री लिट् परस्मैपदे नल् श्री नल् तिप् तिपः नल् आदेशः। अत्र द्वित्वं भवेत्। द्वित्वं तस्य अभ्यासकार्याणि च भवेयुः। नल् इत्यत्र अत्र शि इति भवेत्। हलादिशेषः श्री अत्र अकारः नित् अचो ञणिति इति वृद्धिः भवेत्। एचो यवायावः शिश्राय शिश्राय इति भवेत्। शिश्राय शिश्राय द्विवचने एतत्तु समानम् अतुस् शिश्री अतुस् न अत्र वृद्धिर्न भवेत्। अयं तु कित् कित्वं वर्तते। असंयोगा लिट् कित् इति अस्य कित्वं वर्तते। तस्मात् गुणवृद्धिः न स्तः। नित्वं नास्ति तस्मात् वृद्धिर् अचोञणीति इति वृद्धिः न भवेत्। आर्धधातुकगुणोऽपि न भवेत् कित्वात्। तस्मादत्र किं भवेत्? इकारः वर्तते इवर्णः धातोः इवर्णः। अत्र अच् वर्तते धातोः इवर्णः तस्मात् परः अच् वर्तते। किं भवेत्? इयङ्। अचिष्णुधातु भ्रुवाम् इवोः इयङ् वङौ इति सूत्रं भवति। तस्य अपवादः कश्चित् वर्तते वा? एरनेकाचो संयोगपूर्वस्य इत्यस्ति, किन्तु तत् सः अपवादः अत्र न प्रवर्तते। एरनेकाचो संयोगपूर्वस्य इति नास्ति। अस्मात् संयोगपूर्वः वर्तते इकारः। यद्यपि अत्र इकारः वर्तते एः इति इवर्णः वर्तते, किन्तु सः इवर्णः संयोगपूर्वः नास्ति। तत्र संयोगः वर्तते। इवर्णात् पूर्वः संयोगः वर्तते। तस्मात् संयोगपूर्व असंयोगपूर्वः इवर्णः अत्र नास्ति। तस्मात् एरनेकाचो संयोगपूर्वस्य एरनेकाचो संयोगपूर्वस्य इति इयङ् आदेशस्य अपवादः अत्र न प्रवर्तते। तस्मात् इयङ् आदेशः भवेत्। अचिष्णुधातु भ्रुवाम् इवोः इयङ् वङौ इति श्रीय अतुस् शिश्रियतुः शिश्राय शिश्रियतुः शिश्रियुः इति स्यात्। मध्यमपुरुषे एकवचने थल् तत्र थलि इड् भवेद्वा न वा? धातोः उदात्तत्वात्
किं भवेत्? इड् भवेद्वा न वा? इट् भवेत्, तत्र इट् भवेत्, इड् निषेधः नास्ति, तस्मात् इट् भवेत् तत्र। ईथ सर्वत्र इड् भवेदेव, इड् विकल्पः अपि अत्र नास्ति धातोः उदात्तत्वात्। शी श्री थ इत्यस्ति, अत्र इडागमः शी श्री इथ किं भवेत्? नित्वं नास्ति, तस्मात् वृद्धिर्न भवेत्, किन्तु आर्धधातुकगुणः भवेत्। ठल् इत्यस्य पित्वात् कित्वं नास्ति, कित्वाभावात् आर्धधातुकगुणः भवेत्। सार्वधातुकार्धधातुकयोः इति आर्धधातुकगुणः अत्र भवेत्। तस्मात् शिश्रे इथ एचोयवायावः ऐ आदेशः शिश्रयिथ शिश्रयिथ इति भवेत्। शिश्रयिथ शिश्रियथुः शिश्रिय। उत्तमपुरुषे नलुत्तमो वा इति नित्वस्य विकल्पः वर्तते, तस्मात् नित्वपक्षे वृद्धिः नित्वाभावपक्षे गुणः इति शिष्याय शिष्य इति रूपद्वयम्। शिष्याय शिष्य, नित्वपक्षे शिष्याय, नित्वाभावपक्षे शिष्य इति रूपद्वयम्। वलि व म तत्र इडागमः, तत्रापि इयङ् आदेशः, तत्र गुणवृद्धिः न स्तः, तस्मात् इयङ् आदेशः। शिश्रीव शिश्रीम इति भवेत्। शिश्रीव शिश्रीम इति भवेत्। शिश्रीव शिश्रीम। शिष्याय शिश्रियतुः शिश्रियुः, शिश्रयिथ शिश्रियथुः शिश्रिय, शिष्याय शिश्रय शिश्रीव शिश्रीम। एवं परस्मैपदपक्षे रूपाणि। आत्मनेपदपक्षः इतः परं विचार्यते, कदा इति न जाने। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।